श्रीमते रामानुजाय नमः। जयति रघुवंशतिलकः कौसल्याहृदयनन्दनो रामः। दशवदननिधनकारी दाशरथि पुण्डरीकाक्षः। कूजन्तं राम रामेति मधुरं मधुराक्षरम्। आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः। शृण्वन् रामकथानादं को न याति परां गतिम्। यः पिबन् सततं रामचरितामृतसागरम्। अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम्। गोष्पदीकृतवारिशं मशकीकृतराक्षसम्। रामायणमहामाला रत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकी शोकनाशनम्। कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः। आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठम्। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलानयरत्नदेवम्। आजानुबाहुमरविन्ददलायताक्षं रामं निशाचरविनाशकरं नमामि। वेदवेद्ये परे पुंसि जाते दशरथात्मजे। वेदप्राचीत सादासि साक्षात् रामायणात्मना। शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा। स याति ब्रह्मणस्थानं ब्रह्मणा पूजते सदा। यः कर्णाञ्जलिसम्पुटैरहरः सम्यक् पिबत्यादरात्। वाल्मीकिर्वदनारविन्दगलितं रामायणाख्यं मधु। जन्मव्याधिजरा विपत्तिमरणैरत्यन्तसोपद्रवम्। संसारं स विहाय गच्छति पुमान् विष्णोपदं शाश्वतम्। तदुपगतसमाससन्धियोगं सममधुरप्रणतार्थवाक्यबद्धम्। रघुवरचरितं मुनिप्रणीतं दशरथसहस्रवदनं निशामयाद्धम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं। बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये